ॐ श्रौत्रार्हन्ति चणैर्गुण्यैर्महर्षिभिरहरदिवन्तोऽष्टूयमानोऽप्यगुणो विभुर्विजयतेतरां पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। नमः सर्वेभ्यः श्रोतृभ्यः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र उत्तरकृदन्तप्रकरणं पठन्तः स्मः। प्रकरणस्यास्य अस्माकं क्रमे पञ्चविंशतितमः पाठः गतपाठः प्रवृत्तः। अस्मिन् पाठे सर्वादौ अस्माभिः सूत्रं पठितम् अपादाने परीप्सायां। तत्र उक्तं परीप्सा त्वरा भवति इति। ततः तत्र परीप्सार्थे गम्यमाने अपादाने कारके उपपदे धातोः णमुल् इति प्रत्ययः भवति इति सूत्रस्य अर्थः दृष्टः। शय्योत्थायं धावति इति तत्र उदाहरणं दृष्टम्। एवं नाम त्वरते यत् अवश्यं कर्तव्यमपि नापेक्षते, शय्योत्थानमात्रमपेक्षते इति तत्र अस्माभिः इदं विवरणं च तत्र पठितं। तदनन्तरं सूत्रं पठितं द्वितीयायां च। तत्र उक्तं परीप्सायाम् इत्येव, नाम तत्र द्वितीयान्ते उपपदे सति परीप्सार्थे गम्यमाने धातोः णमुल् इति प्रत्ययः भवति इति अर्थः दृष्टः। यष्टिग्राहं युध्यन्ते, लोष्टग्राहं युध्यन्ते इति अर्थद्वयं पठितं। क्षन्तव्यः, उदाहरणद्वयं पठितं। तदनन्तरम् अपगुरो णमुलि इति अग्रिमं सूत्रम् अस्माभिः पठितं। तत्र गुरी उद्यमने इत्यस्य एचः आत्वं विकल्पेन भवति, णमुल् यदा परतः भवति इति सूत्रस्य अर्थः दृष्टः। अस्यपगारं युध्यन्ते इति एकमुदाहरणम्। आत्वपक्षे अस्यपगोरं युध्यन्ते इति आत्वाभावपक्षे लघुपदगुणयुक्तं च उदाहरणान्तरं दृष्टं। ततः अग्रिमं सूत्रम् अस्माभिः पठितं स्वाङ्गे ध्रुवे। तत्र द्वितीयान्ते उपपदे तत्रापि अध्रुवे स्वाङ्गे, तद्वितीयान्तम् उपपदम् अध्रुवं स्वाङ्गं भवेत्। सम्यक्। तत्र धातोः णमुल् इति प्रत्ययः भवति इति सूत्रस्य अर्थः अस्माभिः दृष्टः। ततः तत्र भ्रूविक्षेपं कथयति इति उदाहरणं पठितम्। अत्रैव च संशयः उत्पन्नः आसीत्, परन्तु पश्चात् तस्य निवृत्तिः अभूत्। तृतीया प्रभृतिन्यन्यतरस्याम् इति समासविकल्पः अत्र भवति, अतः भ्रुवं विक्षेपम् इत्यपि पक्षे समासाभावोऽपि भवति इति पठितम्। ततः उक्तम् अध्रुवे किं शिरः उत्क्षिप्य येन अङ्गेन विना न जीवनं तद्ध्रुवम् इति तत्र उक्तं। ध्रुवं किम् अध्रुवं किं, नाम ध्रुवं स्वाङ्गं कीदृशम्, अध्रुवं स्वाङ्गं कीदृशम् इत्येतस्मिन् विषये उक्तम्। तदनन्तरं सूत्रं पठितं परिक्लिश्यमाने च। सर्वतः विबाध्यमाने स्वाङ्गे द्वितीयान्ते णमुल् स्यात्, णमुल् इति प्रत्ययः भवति इति अस्य अर्थः सूत्रस्य दृष्टः। ततः तत्र उरः प्रतिपेशं युध्यन्ते इति उदाहरणं दृष्टं। कृत्स्नम् उरः पीडयन्ते इति तस्य च अर्थः दृष्टः। तदनन्तरम् उरोविदारं प्रतिचस्करे नखैः इति उदाहरणान्तरं, नाम काव्यस्य उदाहरणमत्र दृष्टं। सूत्रमिदं किमर्थं तत्र उक्तं ध्रुवार्थमिदम् इति।
सम्यक्। तदनन्तरं सूत्रं पठितमस्माभिः विशिपतिपदिस्कन्दां व्याप्यमाना सेव्यमानयोः। तत्र उक्तं द्वितीयायामित्येव, नाम उपपदमत्र द्वितीयान्तमेव अपेक्षितं। ततः उक्तं द्वितीयान्ते उपपदे विष्यादिभ्यः णमुल् स्याद् व्याप्यमाने आसेव्यमाने चार्थे गम्ये। ततः गेहादिद्रव्याणां विष्यादिक्रियाभिः साकल्येन सम्बन्धः व्याप्तिः क्रियायाः पौनः पुण्यमासेवा इति उभयोः अर्थयोः स्पष्टीकरणं कृतं। ततः उक्तं नित्यवीप्सयोः इति द्वित्वं तु न भवति, समासेनैव स्वभावतस्तस्य उक्तत्वात्। यद्यपि आभीक्ष्ण्यणमुलुक्तः एव, तथापि असति हि आसेवार्थकणमुली आभीक्ष्ण्यणमुलः तृतीयाविवृतिन्यनतरस्याम् इत्यत्र सङ्ग्रहाभावात् उपपदसंज्ञार्थम् आसेवायाम् इह पुनर्विधिः। नाम सूत्रस्य प्रयोजनं नितान्तं भवत्येव इत्युक्तम्। ततः गेहानुप्रवेशमास्ते इति अग्रे तत् नाम उदाहरणानि दृष्टानि। तर्हि एवं समासविकल्पे समासाभावे गेहं गेहम् अनुप्रवेशम् इति, अथवा गेहम् अनुप्रवेशम् अनुप्रवेशम् इति, नाम तत्र द्वित्वं नित्यवीप्सयोः इत्यनेन एव भवति इत्युक्तम्। ततः उक्तम् एवं गेहानुप्रपादं गेहानुस्कन्दम् इति इमानि उदाहरणानि दृष्टानि। तत्र उक्तम् असमासे तु गेहस्य णमुलन्तस्य च पर्यायेण द्वित्वं, यच्च प्रथमे उदाहरणे द्वित्वपूर्वकतया उदाहृतमेव। सम्यक्। ततः अग्रिमं सूत्रं तत्र पठितमस्माभिः अस्य तिदृशोः क्रियान्तरे कालेषु इति। तस्य अर्थः दृष्टः। आदौ क्रियान्तरशब्दस्य अर्थः बोधितः। क्रियान्तरम् अन्तरयति व्यवधत्ते इति क्रियान्तरः। तस्मिन् धात्वर्थे वर्तमानात् अस्य ते स्त्रिशतेश्च कालवाचिषु द्वितीयान्तेषु उपपदेषु णमुल् स्यात् इति अर्थः दृष्टः। द्व्यहात्यासङ्गाः पाययति इति एकमुदाहरणं। द्व्यहमत्यासम् इति समासाभावपक्षे उदाहरणं। ततः त्रिषधातुसम्बद्धं द्व्यहतर्षम् इति उदाहरणं। द्व्यहन्तर्षम् इति समासाभावपक्षे उदाहरणं। तत्र अर्थः च उक्तः अत्यसनेन तर्षणेन वा गवां पानक्रिया व्यवधीयते इति। नाम व्यवधानं कथमित्युक्तम्। अर्थः च उक्तः अद्य पाययित्वा द्व्यहम् अतिक्रम्य पुनः पाययति इत्यर्थः। ततः अग्रिमं सूत्रं पठितम् अन्तिमं च गतपाठे नाम्न्यादिशिग्रहोः इति। नाम नामन् इति उपपदे द्वितीयान्ते आङ् पूर्वकदिशेः ग्रहधातोश्च णमुल् प्रत्ययः भवति इति पठितम्। तत्र नामादेशमाचष्टे नामग्रहम् आह्वयति इति उदाहरणं। नामग्राहम् आह्वयति इति उदाहरणद्वयम् अस्माभिः तत्र पठितम्। एतद् अन्तिमं सूत्रं गतपाठे प्रवृत्तं। गतपाठस्य अन्ते व्याख्यापङ्क्तयः इत्थम् आसन्। असमासेत्विति व्याप्तिणमुलिगेहस्य व्याप्यमानत्वाद्द्वित्वम् आसेवायां णमुलितो णमुलन्तस्य द्वित्वं क्रियापौनः पुण्यस्य एव आसेवात्वादिति भावः। अस्य तिदृशोः द्व्यहात्यासमिति द्व्यहमतिक्रम्य इत्यर्थः। अतिपूर्वादस्य ते णमुल् द्व्यहतर्षमिति द्व्यहन्तृष्णावतीः कृत्वा इत्यर्थः। नाम्न्यादिशिग्रहोः नाम्नि
आदिशि ग्रहोरिति छेदः पञ्चम्यर्थे षष्ठी द्वितीयान्ते नामन् उपपदे आङ् पूर्वकाद्दिशेः ग्रहधातोश्चरणमुल्लित्यर्थः इति एतावत्पर्यन्तं च व्याख्याभागं वयं गते पाठे पठितवन्तः। अयम् अस्मत्क्रमे पञ्चविंशतितमः पाठः अस्य उत्तरकृदन्तप्रकरणस्य प्रवृत्तः अभूत्। अधुना तावत् अस्माकं क्रमे षड्विंशतितमः पाठः अस्य उत्तरकृदन्तप्रकरणस्य आरब्धः भवति। अस्मिन् पाठे सर्वादौ अस्माभिः अग्रिमं यत् सूत्रं पठनीयं वर्तते तत् सूत्रं प्रति व्याख्याता इङ्गितं करोति। अव्यये यथाभि मूले समग्रं सूत्रं यदि वयं पठामः तर्हि तत्र सूत्रं दृश्यते। अव्यये यथाभिप्रेताख्याने क्रियः त्वाणमुलौ इति सूत्रं भवति। अस्य पदच्छेदः आदौ द्रष्टव्यः। तत्र अव्यये इति सप्तम्यन्तं पदं भवति। अयथाभिप्रेताख्याने इत्यपि सप्तम्यन्तं भवति। कृञः इति पञ्चम्यन्तं भवति। त्वाणमुलौ इति प्रथमान्तं भवति। धातोः प्रत्ययः परश्च एते च अधिकाराः अत्र लभ्यन्ते। ततः प्रकृते किं किम् अनुवर्तते इत्यपि विचारः कर्तव्यः, विग्रहः अपि ज्ञेयः। तत्र अयथाभिप्रेताख्याने यथाभिप्रेतं नाम अभिप्रेतम् अनतिक्रम्य यथाभिप्रेतम् इति विग्रहः वक्तुं शक्यः वा द्रष्टव्यः। न अयथाभिप्रेतम् अयथाभिप्रेतं नञ्तत्पुरुषः भवति। अव्ययीभावगर्भनञ्तत्पुरुषः भवति। एवं खलु। अयथाभिप्रेतस्य आख्यानम् अयथाभिप्रेताख्यानं तस्मिन् अयथाभिप्रेताख्याने त्वाच अणमुल्च त्वाणमुलौ इति इतरेतरयोगद्वन्द्वः च अत्र भवति। प्रकृते किं किम् अनुवर्तते इति पश्यामः। विशेषण अनुवर्तनं नाम अधिकाराणामेव धातोः प्रत्ययः परश्च। सम्यक् अस्तु। व्याख्याता किं कथयति इति पश्यामः। अप्रियस्य नीचैः कथनं प्रियस्य उच्चैः कथनं च अभिप्रेतम् इष्टम्। अभिप्रेतशब्दद्वारा इदमत्र इष्टं वर्तते इति भावः। तद्विपरीतम् अनभिप्रेतं तदाह अयथाभिप्रेताख्यानं नाम इति मूले पश्यन्तु। अयथाभिप्रेताख्यानं नाम अप्रियस्य उच्चैः प्रियस्य च नीचैः कथनम्। अप्रियं यद् वर्तते तस्य उच्चैः, प्रियं च यद् वर्तते तस्य नीचैः कथनम्। व्याख्याता कथयति तृतीया प्रभृतीन्यन्यतरस्याम् इति समासविकल्पं मत्वा आह उच्चैः कृत्य उच्चैः कृत्वा। कथयति समासपक्षे ल्यबिति भावः। एवं खलु। तर्हि प्रकृते वस्तुतः सूत्रार्थः कः नाम अयथाभिप्रेताख्याने गम्यमाने तत्र अव्यये उपपदे अव्यये इति उक्तं खलु। उपपदमत्र अव्ययमेव अपेक्षितं वा न वा। क्रियधातोः क्त्वा प्रत्ययः अपि भवति, णमुल् इत्यपि प्रत्ययः भवति इति भावः। सम्यक्। अतः तत्र उच्चैः कारं
इति तु अणमुलः पक्षे, परन्तु मूले पश्यन्तु उच्चैः कृत्य नाम उच्चैस् इति अव्यये सति कृधातोः क्त्वा भवति, प्रकृतसूत्रेणैव तस्य स्थाने ल्यबादेशः भवति। समासाभावपक्षे तु तृतीयाभिवृद्धिन्यन्यतरस्य तदा तु तत्र क्त्वा प्रत्ययः भवति, समासश्च न भवति, उच्चैः कृत्वा इत्येव। अणमुलः पक्षे उच्चैः कारं प्रियमाचष्टे नाम यत् प्रियं वर्तते तत् उच्चैः कृत्य उच्चैः कृत्वा उच्चैः कारम् आचष्टे इति भावः। व्याख्याता कथयति उच्चैः कारमिति अत्र समासतदभावयोर्नास्ति विशेषः इति। क्व उच्चैः कारम् इत्यपि भवितुम् अर्हति, उच्चैः कारम् इत्यपि भवितुम् अर्हति। नाम कारमिति अं तथैव स्थास्यति, अत्र विशेषः नास्ति। क्त्वाः विषये तु विशेषः वर्तते एव। तत्र तु एकत्र क्त्वा वर्तते, अपरत्र च णमुल् वर्तते इति भावः। सम्यक्। एवमेव अन्यत् उपपदमपि स्वीकरोति। नीचैः कारं नीचैः कृत्य नीचैः कृत्वा, अत्र समासः नास्ति। नीचैः कारं प्रियं ब्रूते इति अस्ति। परन्तु तत्र उक्तं अप्रियस्य उच्चैः प्रियस्य च नीचैः कथनम्। अतएव उच्चैः कारमित्यत्र प्रियमाचष्टे इति न अप्रियमाचष्टे इति अस्ति। यदि मया तत्र दोषेण उक्तं स्यात् तत् परिष्कुर्वन्तु। अप्रियम् आचष्टे इति वर्तते। सम्यक्। कथयति स्वरे तु विशेषः नाम समासः यत्र भवति तत्र समाससम्बद्धः स्वरः प्रवर्तते, समासाभावे सः स्वरः न प्रवर्तते इति तत्र तु विशेषः वर्तते इति अभिप्रायः। सम्यक्। ततः अग्रे पश्यामः। अग्रिमं सूत्रम् अधुना वयं पठामः। अस्मिन् सूत्रे एतावानेव विशेषः अस्ति। मूले व्याख्यायां च सूत्रं दृश्यते तिर्यच्यपवर्गे इति। तिर्यचि इति सप्तमी विभक्तेः एकवचनान्तमिदं भवति। अपवर्गे इति अपि सप्तमी विभक्तेः एकवचनान्तं भवति। सम्यक्। तत्र प्रकृतसूत्रं प्रति अव्यये यथाभिप्रेताख्याने क्रियः क्त्वाणुमुलौ इत्यतः क्रियः इति अनुवर्तते। क्त्वाणुमुलौ इति च अनुवर्तते। धातोः प्रत्ययः परश्च एते च अधिकाराः अत्र सम्पद्यन्ते। तत्र व्याख्याता कथयति तिरश्चीति भवितव्यं सौत्रो निर्देशः इति भाव्यम् इति भाष्यम्। तिरश्चीति भवितव्यं सौत्रः निर्देशः। कः अभिप्रायः? तिरश्चीति भवितव्यं नाम अत्रत्यं भाष्यं यदि पश्यामः तत्र एवमस्ति। अयुक्तो निर्देशः आक्षेपभाष्यं भवति। तिर्श्चीति भवितव्यं नाम तत्र तिर्यचि इति एतस्य कथनापेक्षया तिर्श्चि इति भवितव्यं। सौत्रो निर्देशः तिर्यच्य इति तत्र भाष्ये उक्तं वर्तते। अस्तु। तत्र मूले किं कथयति सूत्रार्थं पश्यामः। तिर्यक् शब्दे उपपदे उपपदमत्र तिर्यक् इति शब्दः अपेक्षितः। क्रियः क्त्वाणुमुलौ स्तः समाप्तौ गम्यमानाय
व्याख्याता कथयति अपवर्ग इत्यस्य विवरणं समाप्ताविति नाम समाप्त्यर्थे गम्यमाने इति भावः। न वा? उदाहरणं पश्यामः। तिर्यक्कृत्यगतः। तर्हि तिर्यक् इति उपपदं भवति, कृधातोः क्त्वा भवति, समासपक्षे उपपदसमासपक्षे प्रकृतक्त्वः स्थाने णमुल् भवति। तिर्यक्कृत्यगतः समासः यदि न स्यात् तर्हि तु तिर्यक् कृत्वा इत्यपि अत्र उदाहरणम् अवगन्तव्यं, द्रष्टव्यम्। णमुलः पक्षे तिर्यक्कारं, समासाभावपक्षे तिर्यक्कारम् इत्यपि स्यात् इति चिन्तयामि। समाप्य गतः इत्यर्थः। कार्यं समाप्य गतवान् इति भावः। अपवर्गे किं तिर्यक् कृत्वा काष्ठं गतः, एवं खलु? अपवर्गार्थः यत्र नास्ति तत्र तु नाम समासः न भवति, एवं खलु? नाम काष्ठं यद् भवति तत् काष्ठं तिर्यक् कृत्वा गतवान् इति भावः, न वा? प्रकृतसूत्रेण प्रकृतेन णमुल् न भवति, परन्तु समानकर्तृकयोः पूर्वकाले इत्यनेन क्त्वा प्रत्ययः एव भवति। प्रकृतसूत्रेण क्त्वा प्रत्ययः णमुल् वा प्रत्ययः न भवति। समानकर्तृकयोः पूर्वकाले इत्यनेन क्त्वा भवति इति कृत्वा समासोऽपि अत्र न भवति इति विशेषः। अयमत्र समासः नास्ति। सम्यक् इति भावः। ततः अग्रे कथयति। एतत् सूत्रगतः विशेषः सम्पन्नः। अग्रिमं सूत्रं प्रति व्याख्याता इङ्गितं करोति। स्वाङ्गे तस्प्रत्यये मूले यदि पश्यामः तर्हि सूत्रं भवति स्वाङ्गे तस्प्रत्यये कृभ्वोः इति। स्वाङ्गे सप्तम्यन्तं भवति, तस्प्रत्यये इत्यपि सप्तम्यन्तं भवति, कृभ्वोः इति षष्ठीविभक्तेः द्विवचनान्तं भवति। स्वस्य अङ्गं स्वाङ्गं तस्मिन् स्वाङ्गे तस्प्रत्ययः यस्मात् व्याख्याता वक्ष्यति, तस्प्रत्ययो यस्मात् बहुव्रीहिः सः तस्प्रत्ययः तस्मिन् तस्प्रत्यये कृभ्वोः, कृ च भू च, कृभ्वौ तयोः कृभ्वोः। पञ्चम्यर्थे षष्ठी द्विवचनं, नाम अत्र पञ्चम्याः अर्थः वस्तुतः वर्तते, परन्तु तस्मिन् अर्थे अत्र षष्ठी विभक्तिः विहिता वर्तते इति व्याख्याता कथयति। तस्प्रत्ययः, तस् इत्यत्र सकारः हल्त्वेन द्रष्टव्यः। मम दोषः अस्ति, लेखनदोषः जातः अस्ति, तत् परिष्करणीयम्। तस्प्रत्ययः यस्मात् इति बहुव्रीहिः। सूत्रार्थः मूलेनोक्तः, अतः व्याख्यात्रा उच्यमानः वर्तते। तस्प्रत्ययान्ते स्वाङ्गे नाम तादृशं स्वाङ्गं यत् तस्प्रत्ययान्तं भवति तच्च उपपदभूतम् अपेक्षितं कथयति। उपपदे क्रियः भुवश्च क्त्वाणुमुलौ इत्यर्थः। क्रियधातोः भूधातोः च णमुल् क्त्वाप्रत्ययः णमुल् प्रत्ययः च भवति इति तत्र सूत्रस्य अर्थः अयमुच्यते। सम्यक् व्याख्याता कथयति इह न यथासङ्ख्यं व्याख्यानात्। कृ एतस्मात् क्त्वा एव, भू इत्येतस्मात् णमुल् इत्येव इति चेत् इति न। अत्र यथासङ्ख्यनियमः नैव प्रवर्तते। सम्यक् व्याख्यानात्, व्याख्यानतः विशेषप्रतिपत्तिः
न हि सन्देहात् अलक्षणम् इति कृत्वा सम्यक्। ततः अस्मिन् सूत्रे एतावद्वानेव विशेषः, परन्तु उदाहरणानि न दृष्टानि, उदाहरणानि द्रष्टव्यानि। मुखतः कृत्यगतः, तर्हि मुखतः अत्र तसिल् इति प्रत्ययः भवति। पञ्चम्यास्तसिल् इति वा अथवा आद्यादिभ्यो उपसङ्ख्यानमिति सार्वविभक्तिकस्तसिः वा। अतः प्रकृते तस्प्रत्ययान्तः प्रत्ययान्तम् उपपदं मुखतः इति अस्ति एव इति कृत्वा क्त्वास्थाने ल्यप्रत्ययः भवति। मुखतः कृत्यगतः। समासाभावपक्षे क्त्वः क्त्वः ल्यप् न भवति, मुखतः कृत्वा गतः। णमुलः पक्षे तु मुखतः कारं समासोऽपि ज्ञेयः, मुखतः कारमिति समासाभावपक्षोऽपि ज्ञेयः। तृतीयाप्रवृत्तिन्यन्यतरस्य इति तु क्रियः त्वाणमुलोः इमानि त्रीणि उदाहरणानि दृष्टानि। भुवः भूधातोः मुखतो भूय समासः अस्ति, एवं खलु। ततश्च समासाभावपक्षे मुखतो भूत्वा, एवम् अणमुलः पक्षे मुखतो भावं समासोऽपि भवति असमासोऽपि भवति। मुखतो भावं सम्यक् एवं खलु। तर्हि मुखतः कृत्य गतः नाम मुखेन सह संस्पृश्य अथवा कृत्वा किमपि गतवान् इति भावः। मुखतो भूय गतः नाम अत्र किञ्चित् साक्षात् अर्थः नापि स्वीक्रियते। नाम पुरतः एव मम मुखस्य अत्यन्तं सकाशादेव भूत्वा गतः इति भावः, एवं किल इति एतावान् विशेषः अस्मिन् सूत्रे भवति। अग्रिमं सूत्रम् अधुना वयं पश्यामः। अग्रे सूत्रं भवति, तत्र उच्यते नाधार्थ। मूले पश्यामश्चेत् न व्याख्याता तु नाधार्थ इति एतावदेव उक्त्वा इङ्गितं क्रियते। मूले सूत्रं पश्यामश्चेत् नाधार्थप्रत्यये च्व्यर्थे इति अस्ति। तत्र नाधार्थप्रत्यये इति सप्तमीविभक्तेः एकवचनान्तं भवति। च्व्यर्थे इत्यपि सप्तमीविभक्तेः एकवचनान्तं भवति। तत्र नाच धाच नाधौ अर्थः अथवा अर्थभूतौ अथवा अर्थः येषां यस्य सः नाधार्थः, नाधार्थश्च प्रत्ययश्च। नाधार्थप्रत्ययः तस्मिन् नाधार्थप्रत्यये विशेषेण अर्थः वक्ष्यते, व्याख्यात्रा वक्ष्यते। व्याख्याता कथयन्नेव अस्ति विग्रहम्, अतः व्याख्यातारमेव आदौ पश्यामः, आरम्भात् पश्यामः। किं कथयति? विनैभ्यां नानायोनसः इति सूत्रे असहत्वे विनैभ्यां न प्रत्ययः विहितः, सः न अत्र अस्ति अस्मिन् सूत्रे, एवं खलु। अग्रे कथयति संख्याया विधार्थे धा इति धा प्रत्ययः विहितः। सम्यक्। तस्य नाम न इति प्रत्ययस्य, धा इति प्रत्ययस्य च, तस्य अर्थ इव अर्थः यस्य सः धार्थः। अग्रे कथयति न प्रत्ययः धार्थकश्च प्रत्ययः यस्मात् इति बहुव्रीहिः। सम्यक् इति बहुव्रीहिः कृतः। तदाह नाधार्थप्रत्ययान्ते इति सूत्रार्थः द्रष्टव्यः। नाधार्थप्रत्ययान्ते च्व्यर्थविषये उपपदे
कृभुवोः क्त्वाणुमुलौ स्तः इति। उपपदं कीदृशमपेक्षितं? नाधार्थप्रत्ययान्तं, नाप्रत्ययान्तं वा धाप्रत्ययान्तं वा। अपि च च्यर्थविषयः गम्यमानः, च्यर्थः विषयः यस्य तादृशे उपपदे कृधातोः भूधातोः च क्त्वा प्रत्ययः अपि च णमुल् प्रत्ययः भवति इति भावः। व्याख्याता कथयति नाप्रत्ययान्ते धार्थप्रत्ययान्ते उपपदे इत्यर्थः। अर्थग्रहणं धाप्रत्ययमात्रे अन्वेति इत्यपि अस्ति भोः। नाप्रत्ययेन सह अर्थग्रहणं नान्वेति तदपि व्याख्यानादेव। तेन धमूयोऽपि ग्रहणं लभ्यते, अतः धमूय अपि अत्र लब्धः भवति। नाप्रत्ययेत् अर्थग्रहणं नान्वेति, तत्र अर्थग्रहणस्य अन्वयः नास्ति। नाप्रत्ययान्ते धार्थप्रत्ययान्ते च्यन्तविषये उपपदे इत्यर्थः। अत एव भाष्ये अर्थग्रहणं किं द्विधा कृत्य द्वैधं कृत्य इत्येव उक्तम्। अतः भाष्यस्य व्यवहारं दृष्ट्वा अपि तदिदं ज्ञातं भवति। सम्यक् भवतु नाम। मूलेऽपि सूत्रार्थं पश्यामः। तत्र उच्यते नाधार्थप्रत्ययान्ते च्यर्थविषये उपपदे कृभुवोः क्त्वाणुमुलौ स्तः इति सूत्रस्य अर्थः भवति। उदाहरणानि अधुना पश्यामः। तत्र अनाना नाना कृत्वा च्यर्थोऽपि अपेक्षितः खलु, ना इति प्रत्ययोऽपि अस्ति। नानाकृत्य नानाकृत्वा नानाकृत्य इति क्त्वा प्रत्ययपक्षे एव, परन्तु समासे ल्यप् भवति। नानाकृत्वा इति तु समासः नास्ति। नाना एतदनन्तरं व्यवधानं किञ्चित्, नाम असंहिता किञ्चित् भवेदेव। मम पुस्तके नास्ति, परन्तु तथा न। नाना इति पृथक्, कृत्वा इति पृथक्। नानाकारम् अत्रापि अत्र णमुल् प्रत्ययः वर्तते। अत्रापि तृतीया विरुदिन्यन्यदर्शयामिति चेत् तर्हि नानाकारं नानाकारम् इति, नाम उभयतापि भेदस्तु न भवति। संहितायाः असंहितायाः च भेदः भवेत्, तावदेव। इतोपि नाप्रत्ययान्तम् इतोपि एकम् उदाहरति। विनाकृत्य समासे क्त्वा ल्यप् भवति। क्त्वा प्रत्ययः तु प्रकृतसूत्रेण एव। विनाकृत्वा इति समासाभावपक्षे, विनाकारम् इति णमुलः च पक्षे। इदानीं भूधातोः नानाभूय समासे क्त्वा ल्यप्, नानाभूत्वा नानाभूत्वा अत्र क्त्वा तथैव। नानाभावम् अत्र णमुल् प्रत्ययः भवति। णमुलि अचुण्यणिति इत्यनेन वृद्धिः भवति, आवादेशश्च भवति। सम्यक् इति अस्ति। ततः अग्रे किं कथयति मूले इति चेत् अनेकं द्रव्यम् एकं भूत्वा एकधा भूय, एकं द्रव्य, इदानीं तदेव धाप्रत्ययान्तस्य उदाहरणम्। एतावता तु नाप्रत्ययान्तस्य एव उपपदस्य उदाहरणं दृष्टम्। इदानीं धाप्रत्ययान्त उपपदस्य उदाहरणम्। अनेकं द्रव्यम् एकं भूत्वा, एवं विग्रहः कर्तव्यः। एकधा भूय इति त्वः ल्यपः पक्षे, एकधा भूत्वा इति समासाभावपक्षे, एकधा भावम् इति णमुलः पक्षे इति भूधातोः आदौ उदाहृतवान्, कृधातोः पश्चात् उदाहरन् अस्ति। एकधा कृत्य इति समासे क्त्वा ल्यप्, एकधा कृत्वा अत्र समासः नास्ति, क्त्वा तथैव भवति। एकधाकारम् अत्र णमुल् प्रत्ययः भवति। सम्यक् इति अस्ति। ततः प्रत्ययग्रहणं किम्? एवं खलु, तत्र नाधार्थप्रत्यये इति नाम प्रकृते तत्र सूत्रार्थः उक्तः नाधार्थप्रत्ययान्ते च्यर्थविषये उपपदे इति।
इदानीं हिरुक् कृत्वा इत्यस्ति, पृथक् भूत्वा इति चापि अस्ति। एतद् उभयमपि प्रत्ययान्तत्वं न भजते, न वा? हिरुक् तत्र हिरुक् इति अव्ययं वर्तते, पृथक् इत्यपि अव्ययं वर्तते। परन्तु अस्य प्रत्ययान्तत्वं नास्ति। प्रत्ययान्तत्वं नास्ति इति कृत्वा प्रकृते प्रकृतसूत्रेण क्त्वाप्रत्ययः वक्तुं न शक्यः, अन्यथा समासः अपि स्यात्। प्रकृते तु समासः नास्ति। प्रकृते तु क्त्वाप्रत्ययः तत्र समानकर्तृकयोः पूर्वकाले इत्यनेन एव द्रष्टव्यः। समीचीनम्। अतः समासः अत्र हिरुक् कृत्वा इति संहितावशात् मेलयित्वा लिखितं वर्तते। वस्तुतः नायमत्र समासः इति द्रष्टव्यम्, अवगन्तव्यं च। सम्यक्। इति एतावान् विशेषः अस्मिन् सूत्रे भवति। अग्रिमं सूत्रम् अधुना वयं पठामः। अग्रे मूले व्याख्यायाञ्च सूत्रं दृश्यते। तूष्णीमि भुवः इत्यस्ति। तूष्णीमि इति सप्तमी विभक्तेः एकवचनान्तं भवति। भुवः इति पञ्चम्यन्तं, पञ्चमी विभक्तेः एकवचनान्तं भवति। सम्यक्। तत्र प्रकृतसूत्रं प्रति अव्यये यथाभिप्रेताख्याने क्रियत्वाणुमलु इत्यतः क्त्वाणुमलु इत्यनुवर्तते। धातोः प्रत्ययः परश्च एते च अधिकाराः अत्र सम्पद्यन्ते। सम्यक्। तत्र व्याख्याता कथयति। आदौ सूत्रार्थं पश्यामः मूले। तूष्णीं शब्दे उपपदे, तूष्णीम् इति मकारान्तम् अव्ययमेकं वर्तते। भुवः क्त्वाणुमुलौ स्तः, नाम भूधातोः क्त्वाप्रत्ययः णमुल् इति प्रत्ययश्च भवति। व्याख्याता कथयति ननु स्वाङ्गे तस्प्रत्यये कृभोः इत्यतः अनुवृत्त्यैव सिद्धे भूग्रहणं व्यर्थमित्यत आह। भूग्रहणं सूत्रे किमर्थं कर्तव्यं? क्रियोनिवृत्त्यर्थमिति मूले पश्यन्तु। भूग्रहणं क्रियोनिवृत्त्यर्थं, परन्तु ततः पूर्वम् उदाहरणानि अपि मूले प्रदत्तानि यानि वर्तन्ते तान्यपि पश्यामः। तूष्णीं भूय, अत्र तूष्णीमिति उपपदे भूधातोः क्त्वा तस्य ल्यप्। तत्र उपपदसमासाभावपक्षे तु क्त्वाप्रत्ययः एतेनैव, परन्तु ल्यप् न भवति समासाभावात्। तूष्णीं भूत्वा, तूष्णीं भावम् इति णमुलः पक्षे भवति। अचम्यणितित्तेन निवृत्तिः भवति आवादेशश्च। सम्यक्। ततः तत्र उक्तमेव भूग्रहणं क्रियोनिवृत्त्यर्थं, कृधातुः अत्र यथा सम्बध्येत, अन्यथा तूष्णीं कृत्य, तूष्णीं कृत्वा, तूष्णीङ्कारम् इत्यादीनि अनिष्टानि रूपाणि अपि उपलब्धानि स्युः। तानि इमानि न लभ्येरन् इत्येतदर्थं प्रकृते तत्र भूग्रहणं कृतं वर्तते इति विशेषः उक्तः। मित्राणि, अन्तिमम् अधुना सूत्रं वयम् अस्य उत्तरकृदन्तप्रकरणस्य पठामः। अग्रे व्याख्याता समग्रं सूत्रं पठन् अस्ति। मूलेपि सूत्रम् अस्ति यत् पश्यामः। अन्वच्यानुलोम्ये इति अस्ति तत्र सूत्रम्। अन्वचि, किम्? अन्वचि इति सप्तम्यन्तम् अत्र प्रथमं पदं वर्तते। आनुलोम्ये इति
अपि सप्तमी विभक्तेः एकवचनान्तं भवति। तत्र तूष्णीमि भुवः इत्यतः भुवः इत्यनुवर्तते। अव्ययेधाभिप्रेताख्याने क्रियः क्त्वाणुमलो इत्यतः क्त्वाणुमलो इत्यनुवर्तते। धातोः प्रत्ययः परश्च एते च अधिकाराः अत्र सम्पद्यन्ते। सम्यक्। तत्र व्याख्याता कथयति अनूचीत्येव वक्तुमुचितं सौत्रोऽयं निर्देशः। अनूचि इति उच्यते चेदेव उचितं। तत्र अन्वचि इति सौत्रः निर्देशः वर्तते इति अयं कथयति। तिर्यच्यपवर्गे इति वत्, नाम यथा तिर्यच्यपवर्गे इत्यत्र भाष्ये उक्तं तद्वत् अत्रापि तथैव वक्तुं शक्यते इति अस्य ग्रन्थकर्तुः अभिप्रायः। भवतु। आनुलोम्यम् आनुकूल्यं नाम आनुलोम्यं नाम किम्? आनुकूल्यम् इति आनुलोम्यस्य अर्थः भवति। सूत्रार्थं पश्यामः मूले। अन्वक् शब्दे कः शब्दः? अन्वक् शब्दः। अन्वक् शब्दे उपपदे भुवः क्त्वाणुमुलौ स्तः। भूधातोः क्त्वा प्रत्ययः णुमुल् प्रत्ययश्च भवति आनुकूल्ये गम्यमाने। अन्वक् भूय आसते आस्ते नाम अनुकूलतां दृष्ट्वा सर्वं अनुकूलो भूत्वा वा उपविशति इति भावः। सम्यक् इत्यस्ति। तर्हि प्रकृते त्वा प्रत्ययः प्रकृतसूत्रेण तस्य स्थाने ल्यबादेशः भवति। अन्वक् भूत्वा इति त्वा प्रत्ययपक्षे नाम समासः नास्ति, अतः त्वा तथैव तिष्ठति। सन्धिवशात् तत्र समीपे नाम संहिता दृश्यते। क्षन्तव्यः, संहितावशात् तत्र सामीप्यं दृश्यते। णमुलः पक्षे अन्वग्भावम् आस्ते इत्यस्य सर्वत्र अनुषङ्गः ज्ञेयः इति अस्ति। तत्र अर्थं कथयति पृष्ठतो भूत्वेति। मूले पश्यन्तु। अग्रतः पार्श्वतः पृष्ठतः वा अनुकूलः भूत्वा आस्ते इत्यर्थः। व्याख्याता वदति अग्निप्रथमाः प्रतिपद्यन्ते अन्वगध्वर्युः इत्यादौ अन्वक् शब्दस्य पृष्ठभागे प्रसिद्धेरिति भावः। नाम तत्र यागविधिना तत्र अस्य प्रयोगस्य समन्वयनं कुर्वन् वर्तते। अर्थगतं समन्वयनं कुर्वन् वर्तते व्याख्याता। सम्यक्। दलकृत्यमुच्यते मूले। आनुकूल्ये किम्? अन्वग् भूत्वा तिष्ठति, पृष्ठतो भूत्वा इत्यर्थः। अत्र तु आनुकूल्यविषयः नास्ति। आनुकूल्यविषयः प्रकृते नास्ति इति कृत्वा तत्र प्रकृतसूत्रेण क्त्वा वा णमुल् वा न भवति। समानकर्तृकयोः पूर्वकाले इत्यादिभिः एव तत्र इत्यनेनैव तत्र क्त्वा प्रत्ययः द्रष्टव्यः। तेन तु विहितस्य क्त्वा प्रत्ययस्य समासः तेन तु विहितः क्त्वा प्रत्ययः समासं न प्राप्नोति इति विशेषः। एवं खलु इति प्रकृते एतत् सूत्रगतः विशेषः दृष्टः। व्याख्याता कथयति इत्युत्तरकृदन्तप्रकरणं। मूले च उक्तम् इत्युत्तरकृदन्तप्रकरणं। सम्यक्। ततः अग्रे उत्तरार्धसमाप्तौ श्लोकद्वयं कथयति ग्रन्थकारः मूले। तदपि पश्यामः। कथयति इत्थं लौकिकशब्दानां दिङ्मात्रमिह दर्शितं। केवलं दिङ्मात्रं दर्शितं। एतावत्पर्यन्तं मुनित्रयं नमस्कृत्य ततः विस्तरस्तु यथाशास्त्रं दर्शितः शब्दकौस्तुभे। नाम शास्त्रम् अनतिक्रम्य अथवा शास्त्रं पुरस्कृत्य शब्दकौस्तुभाख्ये ग्रन्थे अयं नाम विस्तरेण तत्र मया उक्तं वर्तते इति भावः। शब्दकौस्तुभग्रन्थः लभ्यते, परन्तु समग्रः न लभ्यते वर्तमानः।
अग्रे च कथयति भट्टोजिदीक्षितकृतिः सैषा सिद्धान्तकौमुदी प्रीत्यै भूयात् भगवतः भवानी विश्वनाथयोः। एतावत्पर्यन्तमेव सिद्धान्तकौमुदी इति भावः न वा। अग्रे यद्यपि वैदिकप्रक्रिया वर्तते, तां वैदिकप्रक्रियाम् अपि च स्वरप्रकरणम् एतत् सर्वमपि तत्प्रकरणद्वयस्यापि सिद्धान्तकौमुद्यामेव अन्तर्भावः भवति। परन्तु प्रकृते मध्ये मङ्गलत्वेन तत्र भवानीशङ्करयोः कृते मम अयं ग्रन्थः समर्पितः भवतु इति कृत्वा एवं रीत्या अत्रापि कथयन् अस्ति। वस्तुतः इति सिद्धान्तकौमुदीग्रन्थः सम्पन्नः इति इतः अग्रे न कथयिष्यति, अत्रैव कथयति। वस्तुतः सिद्धान्तकौमुदी नाम पूर्वार्धम् उत्तरार्धम् इति। स्वरप्रक्रिया वैदिकप्रक्रिया तु न सर्वस्यापि विषयः, विशिष्टस्य कस्यचित् अधिकारिणः एव विषयः इति कृत्वा तत् पृथक्तया उक्तम्। अधिकारिणः नाम सामर्थ्यं यस्य वर्तते तद् अवगन्तुं, तत् वैदिकं कर्म कर्तुं, तेषां मन्त्राणां विनियोगं सद्विनियोगं कर्तुं यस्य सामर्थ्यं वर्तते सः सामर्थ्यवान् हि एव च अधिकारं वहति। सामर्थ्यं च यस्मिन् कस्मिन्नपि भवितुम् अर्हति। सामर्थ्यमेव यदि नास्ति तर्हि तस्य तु लौकिकप्रकरणे अपि अधिकारः नास्ति, नाम पठितुमेव न सः न शक्नोति तर्हि वराकः किं करिष्यति। श्रमं यदि करोति, पठितुं यदि इच्छति, अर्हति, ग्रहणशक्तिः वर्तते, तर्हि निश्चयेन सर्वत्र अधिकारः भवत्येव। अस्तु, दीक्षितमतम् इदं न दीक्षितग्रन्थविभागः एषः। अतः तन्मते तस्य ग्रन्थं पठन्तः स्मः इति कृत्वा तस्य क्रमः अस्माभिः आश्रयणीयः एव भवति। कथयति तत्र मूले पश्यन्तु। इति श्रीभट्टोजिदीक्षितविरचितायां सिद्धान्तकौमुद्याम् उत्तरार्धं समाप्तं। सम्यक्। ग्रन्थस्य पूर्वार्धभागः भवति, उत्तरार्धभागः भवति, भागद्वयं भवति खलु। अत्र पूर्वार्धभागः सम्पन्नः। सम्यक्। अपि च अस्माकं बालमनोरमाकारः वासुदेवदीक्षितवर्यः अपि एतावत्पर्यन्तमेव अस्माभिः सह आसीत्। इतः परं सः अग्रे अस्माभिः सह न भविष्यति, परन्तु अस्माकं हृदये तु सः अस्ति एव। यतः बालानाम् अस्माकं बोधः तेन एतावता कारितः इति कृत्वा नितान्तं कार्तज्ञं सप्रणामं तस्मै पुण्यात्मने अपि अस्माकं सर्वदा अस्ति एव। अतः सः अपि कथयति इत्युत्तरकृदन्तप्रकरणं। ततः आत्मपरिचयं किञ्चित् कथयति। पश्यन्तु, तदपि एकवारं पठित्वा वयं पाठसमाप्तिं कुर्मः। पश्यन्तु किं कथयति। इति श्रीमत् सन्तत सन्तन्यमान श्येनकूर्म षोडशार रथचक्राकारादि बहुगुणविराजमान प्रौढा परिमितमहाध्वरस्य श्रीशाहजी शरभजी तुक्कोजी भोसल चोल महिमहेन्द्रामात्यधुरन्धरस्य श्रीमत आनन्दराय विद्वत्सार्वभौमस्याध्वर्युण पञ्चपुरुषी पोष्येण बाल्ये एव तद्दया निर्वर्तिता परिमित अग्निविजृम्भित वाजपेय सर्वपृष्ठाप्तोर्यमा प्रमुख मख संतर्पित शतमख प्रमुख बर्हिमुखेन पदवाक्य प्रमाण पारावार पारिणाग्र जन्म विश्वेश्वर वाजपेय याजितो लब्धविद्या वैषद्येन अध्वरमीमांसा कुतूहलवृत्ति निर्माण प्रकटित सर्वतंत्र स्वातंत्र्येण बौधायनापस्तंभ
कात्यायनाश्वलायन द्राह्यायणादिकल्पसूत्रतद्भाष्यपारीण महादेव वाजपेय याजिसुतेन अन्नपूर्णाम्बा गर्भजातेन वासुदेवदीक्षितविदुषा विरचितायां सिद्धान्तकौमुदी व्याख्यायां बालमनोरमायाम् उत्तरार्धं सम्पूर्णम्। सम्यक्। तत्त्वबोधिनिकारः अपि अत्रैव उपसंहरति। इति श्रीमत्परमहंसपरिव्राजकाचार्य वामनेन्द्रसरस्वतीज्ञानेन्द्रसरस्वतीकृतायां सिद्धान्तकौमुदी व्याख्यायां तत्त्वबोधिन्याख्यायां कृदन्तं समाप्तं। यद्यपि तत्त्वबोधिनी अस्माभिः न पठिता, समाप्ता चेयं तत्त्वबोधिनी इति यथा कथयति, समाप्ता चेयं बालमनोरमा इति यद्यपि नोक्तवान्, परन्तु बालमनोरमा एतावत् पर्यन्ता एव लभ्यते। सम्यक्। इति उत्तरार्धं सम्पन्नं, कृदन्तप्रकरणं सम्पन्नं, तत्र बालमनोरमा व्याख्या च सम्पन्ना। अस्माकं क्रमे उत्तरकृदन्तप्रकरणस्यास्य षड्विंशः अन्तिमः च एषः पाठः सम्पन्नः। अग्रिमं प्रकरणं वैदिकप्रक्रियाख्यं प्रकरणमादाय वयम् उपस्थिताः भविष्यामः। नमः सर्वेभ्यः श्रोतृभ्यः भवद्भ्यः। श्रौत्रार्हन्ति जनैर्पुण्यैर्महर्षिभिरहरदिवन्तोष्टुय्यमानोऽप्यौणो विभुर्विजयतेतरां। पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। इतः परं वयम् उभयविधं मङ्गलं कुर्मः। यतः इतः अग्रे वैदिकप्रक्रियायां वा स्वरप्रकरणे वा केवलस्य तृतीयाध्यायस्य प्रत्ययविषय एव वक्ष्यते इति नास्ति। अतः मुनित्रयम् इत्यतः आरभ्य उत्तरार्धस्यापि मङ्गलश्लोकं च आहत्य श्लोकद्वयं पुरस्कृत्य वयमग्रे मङ्गलं प्रत्यहं करिष्यामः। नमः सर्वेभ्यः श्रोतृभ्यः भवद्भ्यः पुनः नमामि।